ध्यानश्लोकङ्गल् अगजाननपद्मार्गं गजाननम् अहर्निशम् अनेकतन्तं भक्तानामेकतन्तमुपास्महे श्रीमहागणपतये नमः कुरवे सर्वलोकानां विषजे भवलोकिनां नृतये सर्वविद्यानां दक्षिणामूर्तये नमः अस्मत्कुरचरणरविन्दाभ्यां नमः పీతాంబరం కరవిరాజితంగుచక్రం గౌమోదికీం సరసిజం కరుణాసముద్రం రాధాసహాయమతి సుందరమంతా పాదాలేషమనిషం హృది భావ్యామి పదిమూనాక్షవదం సాంత్రమిట్ हिरण्याक्षं तावत् वरदपवतन्वेषणपरं सरन्तं साम्बर्ते वयसि निजङ्गापरिमिते भवद्भक्तो गत्वा कपटपटुतीर्नारदमुनिः चनैरुचे नन्दन् तनुजमभिनिन्दं स्तव बलं समायाविष्णोर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमितमिति तेनाभिगदितः नदन् क्वासौ क्वासा विदिशमुनिना दर्शितपतः भवन्तं सम्प्रापत् तरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृह इति असन्तं बहुतरैः तुरग्धैर्विध्यन्तं तितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि सहितां स्वे नमः सा भयो कदा बाणौ दैत्ये स्वමබಿගृහිਤോන් නදකਤോ නිಿಯුತੇන ಕರீடන්න කඩගඩරವෝਤ කੁஷಷ්ಟವಯਤਨ රणോಲ කௌසುക്കಯන් මලදිಿಸුර සංගේत्र්‍රදමமும் නිරන්ತಯਫ චන්ධಯತәһе ප්‍රදමම ਦിධಾ್ರ ජකਦಿශே කதோോन மਰ್த்தਤಸමಿನ තவකළು කධാಯಾම් තිಿතිබುವහැ කದಕಾದਤಭೂமು, झडति पतिदायामह भोः मृदु स्मेरास्यस्त्वं धनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि तदा नो रुरुशिषे तदशूलं काल प्रतिमऋषिदैत्ये विसृजति त्वयि चित्तन्येनत् करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या सकलविदुतं स्वान् समदनोत् कलन्माये मायाः त्वयि किल जगन्मोकनगरीः भवच्छक्रज्योतिष्कनलवनिपादेन विदुते ततो मायाचक्रे विदितगनरोषान्दमनसं करिष्ठाभिर्मुष्टि प्रहृतिभिरभिग्नन्दमसुरम् कराक्रेण स्वेन श्रवणपदमूले निरवतिः महाकायः सोऽयं तव करसरोजप्रमदितो कलत्रक्तो वक्रात् अबतृषिभिश्लाघितहतिः तदा त्वामुत्ताम प्रमदपरविद्योदिहृदयाः मुनीन्द्रासान्त्राभिः सुधिभिरनुवन् अत्तवरतनुम् त्वशि छन्दो रोम स्वभिकुशगनसक्षुघिकृतं चतुर्होता रोङ्घ्रौ चोतरैडा चोतरयिडा गृहजिह्व्या यां ते परमपुरुषः कर्णेन च समसाः विभो सोमो वीर्यं वरदकलदे स्येप्युपसतः मुनीन्द्रैरित्यादि स्तबनमुकरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदक्तिक्षिण्यं सम्प्राप्तः सुकरसविहारी मधुरुपो निरुन्त्या रोगं मे सकलमविवादालयपते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द ॐ नमो भगवते वासुदेवाय